काव्यप्रकाराणां परिचयं दातुम् अयं प्रवासः। भगवत्याः सरस्वत्याः गर्भगृहम् अतीव समृद्धम्। अनादिकालतः नैकानि बहुमूल्यानि काव्यरत्नानि तत्र विराजन्ते। कालौघादपि तेषां तेजः किञ्चिदपि न न्यूनतां गतं। तेषु काव्यरत्नेषु महाकाव्यं, लघुकाव्यं, गद्यकाव्यं, कथासाहित्यं, नाट्यं, चम्पूकाव्यं तथा स्फुटरचनाः इत्यादीनां काव्यप्रकाराणाम् अन्तर्भावः। महाकाव्यं नाम महत्काव्यं, सर्गबद्धो महाकाव्यम् इत्यादीनि तस्य लक्षणानि साहित्यशास्त्रज्ञैः कथितानि। संस्कृतसाहित्ये पञ्चमहाकाव्यानि प्रसिद्धानि। तेषु कालिदासस्य कुमारसम्भवं तथा रघुवंशं, भारवेः किरातार्जुनीयं, माघस्य शिशुपालवधं तथा श्रीहर्षस्य नैषधीयचरितम् एतानि पञ्चमहाकाव्यानि सुप्रसिद्धानि। एतानि पञ्चमहाकाव्यानि नाम संस्कृतसाहित्यस्य पञ्चप्राणाः इति उच्यते। उपमा कालिदासस्य भारवेरर्थगौरवं, दण्डिनः पदलालित्यं, माघे सन्ति त्रयो गुणाः एष श्लोकः एतेषां कवीनां वैशिष्ट्यं कथयति। अन्यानि अपि नैकानि महाकाव्यानि संस्कृतसाहित्ये सन्ति। अश्वघोषस्य बुद्धचरितं तथा सौदरानन्दम् इति महाकाव्यद्वयं विख्यातम्। ऐतिहासिकमहाकाव्यानि अपि नैकानि सन्ति। तत्र कल्हणस्य राजतरङ्गिणी इति महाकाव्यं विख्यातं। जैनकविभिः अपि नैकानि महाकाव्यानि रचितानि। तेषु जटासिंहनन्दी इति कवेः वराङ्गचरितम् इति महाकाव्यं विशेषतः उल्लेखनीयम्। महाकाव्यैः सह लघुकाव्यरचनासु अपि संस्कृतकवीनां महती रुचिः। नैकानि लघुकाव्यानि संस्कृतसाहित्ये विराजन्ते। महाकवेः कालिदासस्य मेघदूतम् इति लघुकाव्यं विशेषत्वेन प्रसिद्धं। महाकविना कालिदासेन एतद् एकम् अपि लघुकाव्यं रचितं स्यात् तर्हि तस्य कीर्तिः यथैव दिगन्ता स्यात् इति उच्यते। तस्य ऋतुसंहारः इति द्वितीयं लघुकाव्यमपि तथैव विख्यातं। भर्तृहरेः शतकत्रयम् इति लघुकाव्यं सुविख्यातं। तत्र शृङ्गारशतकं, वैराग्यशतकं, नीतिशतकम् इति त्रयाणां शतकानाम् अन्तर्भावः। अन्यानि अपि नैकानि लघुकाव्यानि संस्कृतसाहित्ये सन्ति। लघुकाव्यैः सह गद्यकाव्यरचनाः अपि संस्कृतसाहित्ये दृश्यन्ते। पद्यस्य अपेक्षया संस्कृतसाहित्ये गद्यं न्यूनत्वेन अस्ति इति सत्यं। तथापि त्रयः गद्यकवयः विख्याताः, बाणभट्टः, दण्डी तथा सुबन्धुः एते ते त्रयः गद्यकवयः। बाणभट्टस्य कादम्बरी इति प्रदीर्घा कथा अतीव विख्याता। तेन विरचितं हर्षचरितम् इति गद्यकाव्यमपि सुप्रसिद्धं। दण्डिनः दशकुमारचरितम् इति गद्यकाव्यं सुप्रसिद्धं। सुबन्धोः वासवदत्ता इति काव्यं तस्य उल्लेखः सर्वत्र प्राप्यते, किन्तु तत् अद्य न उपलभ्यते। गद्यकाव्यानन्तरम् आगच्छति संस्कृतलघुकथाः। कथासाहित्यमपि संस्कृते विशेषत्वेन दृश्यते। कथासु काश्चन अद्भुतकथाः, काश्चन ऐतिहासिककथाः, काश्चन पुनः नीतिकथाः च। अद्भुतकथासु गुणाढ्यस्य बृहत्कथा इति पैशाची भाषया लिखितः ग्रन्थः, अनन्तरं बृहत्कथामञ्जरी तथा कथासरित्सागर इति ग्रन्थद्वयस्य रूपेण संस्कृतसाहित्ये अन्तर्भूतः। अद्भुतकथासु वेतालपञ्चविंशतिका, सिंहासनद्वात्रिंशिका तथा भोजप्रबन्धः इति ग्रन्थानाम् अन्तर्भावः। बालानां कृते बालान् नीतिः पाठयितुं पञ्चतन्त्रं तथा हितोपदेशः इति ग्रन्थद्वयं क्रमशः पण्डितविष्णुशर्मामहोदयेन तथा नारायणपण्डितेन विरचितं। तद् अद्यापि सुप्रसिद्धम् उपलब्धं च। गद्यकाव्यानन्तरं कथासाहित्यात् अनन्तरम्
आगच्छति नाट्यं। नाट्यं नाम दृश्यकाव्यं। भरतमुनिना देवानां मनोरञ्जनार्थं नाट्यम् इति एष नूतनः कोऽपि काव्यप्रकारः निर्मितः इति कथ्यते। नाट्यं नाम दृश्यकाव्यं। काव्येषु नाटकं रम्यम् इति तस्य ख्यातिः। अतः नैकैः संस्कृतकविभिः नाट्यरचनाः कृताः। भासकविः नाटककारः इति रूपेण विशेषतः ख्यातिं गतः। तस्य 13 नाटकानि विख्यातानि। तेषु स्वप्नवासवदत्तं, प्रतिमा, पञ्चरात्रं, दूतघटोत्कचं, मध्यमव्यायोगः, कर्णभारः, उरुभङ्गम् इत्यादीनां नाटकानाम् अन्तर्भावः। महाकवि कालिदासः तस्य नाट्यरचनार्थम् अपि विख्यातः। तस्य 3 नाटकानि सन्ति। मालविकाग्निमित्रं, विक्रमोर्वशीयं तथा अभिज्ञानशाकुन्तलं। तस्य अभिज्ञानशाकुन्तलं नाटकं विशेषत्वेन ख्यातिं गतं। काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला इति ख्यातिः अनेन नाटकेन प्राप्ता। भवभूतेः 3 नाटकानि संस्कृतसाहित्ये विख्यातानि। महावीरचरितं, मालतीमाधवं तथा उत्तररामचरितम् इति एतानि 3 नाटकानि भवभूतिना विरचितानि। शूद्रकस्य मृच्छकटिकं, विशाखदत्तस्य मुद्राराक्षसं तथा नारायणकवेः वेणीसंहारम् इति नाट्यत्रयम् अपि संस्कृतसाहित्ये विशेषत्वेन विराजते। अन्यानि अपि नैकानि नाटकानि संस्कृतसाहित्ये सन्ति, यथा हनुमन्नाटकम्, अनर्घराघवम् इत्यादीनि। नाटकानाम् अनन्तरम् आगच्छति चम्पूकाव्यं। चम्पूकाव्यं नाम गद्यपद्ययोः मिश्रणम्। एतादृशी काव्यरचना संस्कृतकविभिः महता प्रेम्णा कृता अस्ति। चम्पूकाव्येषु 5 चम्पूकाव्यानि विख्यातानि। भारतचम्पू, रामायणचम्पू, यशस्तिलकचम्पू, विश्वगुणादर्शचम्पू तथा नलचम्पू। एतानि 5 चम्पूकाव्यानि अद्यापि रसिकानां मनः हरन्ति। चम्पूकाव्याद् अनन्तरं नैकाः स्फुटरचनाः संस्कृतसाहित्ये दृश्यन्ते। सुभाषितानां संख्या तु अगणिता। तथैव स्तोत्रसाहित्यं विशेषत्वेन संस्कृतसाहित्ये दृश्यते। एतानि सर्वाणि स्फुटकाव्यानि अपि अतीव मनोहराणि। एवं संस्कृतसाहित्ये महाकाव्यं, लघुकाव्यं, गद्यकाव्यं, लघुकथाः, नाट्यं, चम्पूकाव्यानि तथा स्फुटरचनाः एते काव्यप्रकाराः विराजन्ते। एते सर्वे काव्यप्रकाराः सर्वेषां रसज्ञानां मनांसि हरन्ति इत्यत्र नास्ति सन्देहः।